ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 5 श्लोका 8। शब्दात् व्योम शब्दात् व्योम शब्दात् व्योम ततः ससर्जित विभो ततः ससर्जित विभो ततः ससर्जित विभो। शब्दात् व्योम शब्दात् व्योम शब्दात् व्योम ततः ससर्जित विभो ततः ससर्जित विभो ततः ससर्जित विभो। स्पर्शं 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 ततः मारुतं ततः मारुतं ततः मारुतं ततो मारुतं ततो मारुतं ततो मारुतं। स्पर्शं ततो मारुतं स्पर्शं ततो मारुतं स्पर्शं ततो मारुतं। शब्दात् व्योम ततः समर्जित विभो शब्दात् व्योम ततः समर्जित विभो शब्दात् व्योम ततः ससर्जित विभो। स्पर्शं ततो मारुतं स्पर्शं ततो मारुतं स्पर्शं ततो मारुतं। शब्दात् व्योम ततः ससर्जित विभो स्पर्शं ततो मारुतं शब्दात् व्योम ततः ससर्जित विभो स्पर्शं ततो मारुतं शब्दात् व्योम ततः ससर्जित विभो स्पर्शं ततो मारुतं। तस्मात् रूपम् अथ मह अथ च रसं तस्मात् रूपम् अथ महः अथ च रसं तस्मात् रूपम् अथः महः अथ च रसं। तस्मात् रूपमतो महोऽथ च रसं तस्मात् रूपमतो तस्मात् रूपमतो तस्मात् रूपमतो महो अथ च रसं महोऽथ च रसं महोऽथ च रसं। तस्मात् रूपमतो महोऽथ च रसं तस्मात् रूपमतो महोऽथ च रसं तस्मात् रूपमतो महोऽथ च रसं। तोयं च गन्धं महीम् तोयं च गन्धं महीम् तोयं च गन्धं महीम्। तस्मात् रूपमतो महोऽथ च रसं तोयं च गन्धं महीम् तस्मात् रूपमतो महोऽथ च रसं तोयं च गन्धं महीम् तस्मात् रूपमतो महोऽथ च रसं तोयं च गन्धं महीम्। शब्दव्योम ततः ससर्जित विभो स्पर्शं ततो मारुतं शब्दव्योम ततः ससर्जित विभो स्पर्शं ततो मारुतं शब्दव्योम ततः ससर्जित विभो स्पर्शं ततो मारुतं। तस्मात् रूपमतो महोऽथ च रसं तोयं च गन्धं महीम् तस्मात् रूपमतो महोऽथ च रसं तोयं च गन्धं महीम् तस्मात् रूपमतो महोऽथ च रसं तोयं च गन्धं महीम्। शब्दव्योम ततः ससर्जित विभो स्पर्शं गतो मारुतं तस्मात् रूपमतो महोऽथ च रसं तोयं च गन्धं महीम्। शब्दव्योम ततः ससर्जित विभो स्पर्शं ततो मारुतं तस्मात् रूपमतो महोऽथ च रसं तोयं च गन्धं महीम्। एवं माधव एवं माधव एवं माधव पूर्वपूर्वकलनात् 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 आद्य आद्य धर्म अन्वितम् आद्य आद्य धर्म अन्वितम् आद्य आद्य धर्म अन्वितम् आद्याद्य धर्मान्वितम् आद्याद्य धर्मान्वितम् आद्याद्य धर्मान्वितम्। एवं माधव एवं माधव एवं माधव पूर्वपूर्वकलनात् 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 आद्याद्य धर्मान्वितम् आद्याद्य धर्मान्वितम् आद्याद्य धर्मान्वितम्।
एवं माधव पूर्वपूर्वकलनात् एवं माधव पूर्वपूर्वकलनात् एवं माधव पूर्वपूर्वकलनात् आध्यात्म्यधर्मान्वितम् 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 एवं माधव पूर्वपूर्वकलनात् आध्यात्म्यधर्मान्वितम् एवं माधव पूर्वपूर्वकलनात् आध्यात्म्यधर्मान्वितम् एवं माधव पूर्वपूर्वकलनात् आध्यात्म्यधर्मान्वितम् भूतग्रामम् इमं भूतग्रामम् इमं भूतग्रामम् इमं भूतग्राममिमं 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 त्वमेव भगवन् त्वमेव भगवन् त्वमेव भगवन् प्रकाशयः तामसात् प्रकाशयः तामसात् प्रकाशयः तामसात् प्रकाशयस्तामसात् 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 भूतग्राममिमं त्वमेव भगवन् भूतग्राममिमं त्वमेव भगवन् भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात् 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 भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात् भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात् भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात् एवं माधव पूर्वपूर्वकलनात् आध्यात्म्यधर्मान्वितम् एवं माधव पूर्वपूर्वकलनात् आध्यात्म्यधर्मान्वितम् एवं माधव पूर्वपूर्वकलनात् आध्यात्म्यधर्मान्वितम् भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात् भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात् भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात् एवं माधव पूर्वपूर्वकलनात् आध्यात्म्यधर्मान्वितम् भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात् एवं माधव पूर्वपूर्वकलनात् आध्यात्म्यधर्मान्वितम् भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात् एवं माधव पूर्वपूर्वकलनात् आध्यात्म्यधर्मान्वितम् भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात् शब्दव्योम ततः ससर्जितविभो स्पर्शं ततो मारुतम् शब्दव्योम ततः ससर्जितविभो स्पर्शं ततो मारुतम् शब्दव्योम ततः ससर्जितविभो स्पर्शं ततो मारुतम् तस्मात् रूपमत्तो महोऽथ च रसं तोयं च गन्धं महीम् तस्मात् रूपमतो महोऽथ च रसं तोयं च गन्धं महीम् तस्मात् रूपमतो महोऽथ च रसं तोयं च गन्धं महीम् शब्दव्योम ततः ससर्जितविभो स्पर्शं ततो मारुतम् तस्मात् रूपमतो महोऽथ च रसं तोयं च गन्धं महीम् शब्दव्योम ततः ससर्जितविभो स्पर्शं ततो मारुतम् तस्मात् रूपमतो महोऽथ च रसं तोयं च गन्धं महीम् शब्दव्योम ततः ससर्जितविभो स्पर्शं ततो मारुतम् तस्मात् रूपमतो महोऽथ च रसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनात् आध्यात्म्यधर्मान्वितम् एवं माधव पूर्वपूर्वकलनात् आध्यात्म्यधर्मान्वितम् एवं माधव पूर्वपूर्वकलनात् आध्यात्म्यधर्मान्वितम् भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात् भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात् भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात् एवं माधव पूर्वपूर्वकलनात् आध्यात्म्यधर्मान्वितम् भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात् एवं माधव पूर्वपूर्वकलनात् आध्यात्म्यधर्मान्वितम् भूतग्राममिमं त्वमेव भगवन्
प्रकाशयस्तामसात्। एवं माधव पूर्वपूर्वकलनात् आध्यात्म्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात्। शब्दव्योम ततः ससर्जितविभो स्पर्शं ततो मारुतं तस्मात् रूपमतो महोऽथ च रसं तोयं च गन्धं महीम्। एवं माधव पूर्वपूर्वकलनात् आद्याध्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात्। शब्दव्योम ततः ससर्जितविभो स्पर्शं ततो मारुतं तस्मात् रूपमतो महोऽथ च रसं तोयं च गन्धं महीम्। एवं माधव पूर्वपूर्वकलनात् आद्याद्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात्। शब्दव्योम ततः ससर्जितविभो स्पर्शं ततो मारुतं तस्मात् रूपमतो महोऽथ च रसं तोयं च गन्धं महीम्। एवं माधव पूर्वपूर्वकलनाद् आद्याद्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात्। शब्दव्योम ततः ससर्जितविभो स्पर्शं ततो मारुतं तस्माद् रूपमथो महोऽथ च रसं तोयं च गन्धं महीम्। एवं माधव पूर्वपूर्वकलनात् आध्यात्म्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात्। शब्दव्योम ततः ससर्जितविभो स्पर्शं ततो मारुतं तस्माद् रूपमथो महोऽथ च रसं तोयं च गन्धं महीम्। एवं माधव पूर्वपूर्वकलनाद् आद्याध्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात्। शब्दव्योम ततः ससर्जितविभो स्पर्शं ततो मारुतं तस्मात् रूपमथो महोऽथ च रसं तोयं च गन्धं महीम्। एवं माधव पूर्वपूर्वकलनाद् आद्याध्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तामसात्।